समनस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्धमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाया स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुः शतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्ट समगात् कर्दममागति प्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निवृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मां प्रहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननो सुकोऽन्यवासीत् निजभर्तृगिरा भवन्निषेवाम् निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्धमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्ये कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगात् समनस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितम्